Okay, welcome to Lakshmi Rudraksha Ghar. Hari ओम तत्सत्। ओम विष्णु ओम विष्णु ओम विष्णु। आदित्यादि अद्यः श्रीमद्भगवतो महापुराणपुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य सकलजगत सृष्टिकारिण्यो ब्रह्मणो द्वितीय प्रार्धे श्री श्वेतवाराह कल्पे वैवस्वतमन्वन्तरे अष्टाविंशत्तमे युगे सत्ये त्रेता द्वापरन्ते कलियुगे कलियुगस्य प्रथमचरणे जम्बूद्वीपे भूर्लोके भरतवर्षे भरतखण्डे आर्याव्रतान्तर्गतः नेपालदेशे पाशुपति शुभपुण्य क्षेत्रे षष्ठी संवत्सराणां मध्ये सिद्धार्थी नाम संवत्सरे श्री सूर्य रवि दक्षिणायणे मासतम मासे पौष मासे माघ माघ कृष्ण षष्ठी शुभपुण्यतिथौ आदित्यादि अद्यः काश्यप गोत्रोत्पन्नस्य ओम प्रकाश नाम शर्माहम् अहं मम आत्मन श्रुति स्मृति पुराणोक्त फलप्राप्ति कामनार्थं विशेषतः रुद्रगाडेश्वर महादेव स्थान प्राङ्गणे रुद्राक्ष प्राण प्रतिष्ठा कर्मणं च संकल्प अहं करिष्य। मम अपवित्र पवित्रो वा स्रवावसां गतोऽपि वा स्मरित पुण्डरीकाक्षं सवायाभ्यन्तरशुचिः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्ष्यमामृतात् मृत्युञ्जय महादेवं त्राहि मां शरणागत जन्म मृत्यु जरारोगै पीडितै कर्मबन्धनै। यो फुल चढाइदिनुहोस्, चुडेर एक एकवटा टुक्रा गरेर। ओम श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमस्मिनौ व्यात्तम् ईषण्निखाणा मुम्म इखाणा सर्वलोकम्म इखाणा। हरि ओम मा मनोर्ज्योतिजुखता मा जक्ष बृहस्पति जन्यमिमं तनो त्वरिष्ठं जन्यगुं समिमं दधातु विश्वे देवा संयमा दयन्ताम्। ओम प्रतिष्ठा भन्नुहोस्। ओम ओम प्रतिष्ठा। नमस्ते, welcome to Lakshmi रुद्राक्ष भंडार। आज ये हमारा 1 to 17 मुखी माला ऑस्ट्रेलिया से ओम प्रकाश शर्मा सर ने मंगाया है। ऑस्ट्रेलिया से हमें ट्रस्ट करने के लिए बहुत बहुत शुक्रिया।